ओम धरणर विश्वदर्शद ज्योतिष्कृत सूर्य विश्वमाभासिरोचनम् मदेन्द्वासादयामि ज्योतिष्कृतन्द्वासादयामि ज्योतिर्विदन्द्वासादयामि भास्वदेन्द्वासादयामि ज्वलन्तेन्द्वासादयामि मल्मलाभवन्तेन्द्वासादयामि दीप्यमानान्द्वासादयामि रोचमानान्द्वासादयामि रजस्रान्द्वासादयामि बृहज्योतिषन्द्वासादयामि बोधयन्तेन्द्वासादयामि दीपं दर्शयामि। ओम त्रम्भो पूर्णन्दधाते मधव्योऽसानेते एकधा ब्रह्मण उपहरते एकधैव यजमान दधाते शुद्धाजमनीयं समर्पयामि। परमं परगुं सदा पश्यन्त सूरजः दिवेभजक्षुधा तदं तद्विप्र स्विपण्यभो जागृवां दस्समिन्धते विष्णोर्यत्वारमं परम् आप्यानन्दराजाय सर्वस्तोमोदिरात्र उत्तममहर्भवरि सर्वस्याप्त्यै सर्वस्य ऋत्ये वदेनः आप्नोति सर्वं जगति। विद्महे वासुदेवाय धीमहि प्रचोदयात्। प्रियमेधासो अर्चदा अर्चन्दवत् उदपुरन्न धृष्ट्वर्चदार्चद प्रार्चदः जन्मान्तरकृतानि जातानि दानि प्रणश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां कृपया देव शरणागतवत्सलान्यथा शरणन्नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षो जनार्दन। ध्यानावाहनादिषोडशोपचारपूजा आवाहिता मण्डपस्थितदेवताभ्यो नमः। सुप्रीता सुप्रसन्नाः वरदा भवन्तु। कुबर्का बृहस्पतिप्रसूतास्तानो मुञ्चन्द्वगुंहसः।